श्री गणेशाय नमः। अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः, श्रीसीतारामचन्द्रो देवता, अनुष्टुप्छन्दः, सीताशक्तिः, श्रीमद्हनुमानकीलकं, श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः। अथ ध्यानं। ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासौ वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्काडूरसीता मुखकमलमिलल् लोचनं नीरदामं नानालङ्कारदीपुतं ददतमुरुजटां मण्डनं रामचन्द्रम् इति ध्यानं। चरितं रघुनाथस्य षट्कोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्फलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासीतूर्णधनुर्बाणं बाणिं नक्तं चरान्तकं स्वलीलया जगत्प्रातु माविर्भूतं मजं विभुं। रामरक्षां पठे प्राज्ञा पापग्निं सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजा। कौसल्येलौ दृशौ पातौ विश्वामित्रप्रियश्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वा विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धौ दिव्यायुधः पातौ भुजौ भग्नेशकार्मुका। करौ सीतापतिः पातु हृदयं जामजग्निजित्। मध्यं पातु मखरद्रंसि नाभिं जाम्बवदाश्रया। सुग्रीवेशकटिः पातु शक्तिनी हनुमत्प्रभु। ऊरु रघुत्तमः पातु रक्षकुलविनाशकृत। जानुनी से कृतः पातु जङ्घे दशमुखान्तकः। पादौ विभीषण श्रीद पातु रामोऽखिलं वपुः। एतामराम्बलोपेतां रक्षाय सकृति पठेत् स चिरायु सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योम चारिणं पद्मचारिणः न दृष्टमपि शस्त्रास्त्रे रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरं नरो नैर्लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति। जगज्जैन्त्रेकमन्त्रेण रामनाम्नाभिरक्षितं यत्कण्ठे धारयेत् तस्य करस्था सर्वसिद्धया। वज्रपञ्जरनामेदं यो रामकवचौ स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने रामरक्षामिवाम्बरा तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आरामकल्पवृक्षाणां विराम सकलापदाम् अभिरामश्रीलोकानां रामश्रीमान् स प्रभु। तरणौ रूपसम्पन्नौ सुकुमारौ महाबरौ पुण्डरीकविशालाक्षौ चिरकृष्णाजनाम्बरौ फलमूलाशिलौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकुलनिहन्तारौ त्रायेतानो रघुत्तम। आतसज्ज धनुषा विस्पृशा वक्षया सुगनिसङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणा भद्रतपति सदैव गच्छताम्। सन्नद्धः कवची खड्गी चापबाणो धरो युवा गच्छनं मनोरथस्माकं रामः पातु स लक्ष्मणा। रामो दाशरथी शूरो लक्ष्मणानुचरो बली काकुत्स्थः पूर्ण कौसल्येलो रघुत्तम। वेदान्तवेदयत्नेशा पुराणपुरुषोत्तमा जानकी वल्लभ श्रीमान् अप्रमेय पराक्रमा। इत्येतानि जपे नित्यं मद्भक्तं श्रद्धयान्विता अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दुर्वादलश्यामं पद्माक्षं पीतवासवसं स्तुवन्ति नामधिर्दैर्वैर्न ते संसारिणो नरः। रामं लक्ष्मणं पूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणावरणं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसनदं दशरथतनयं श्यामलं शान्त्यमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवौ रावणारिं। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। श्रीराम राम रघुनन्दन राम राम। श्रीराम राम भरताग्रज राम राम। श्रीराम राम रणकर्कश राम राम। श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्रचरणौ मनसा स्मरामि। श्रीरामचन्द्रचरणौ वचसा गृह्णामि। श्रीरामचन्द्रचरणौ शिरसा नमामि। श्रीरामचन्द्रचरणौ शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रा। स्वामी रामो मत्सखा रामचन्द्रा। सर्वस्वं मे रामचन्द्रो दयालुर्नैनं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा। पुरतो मारुतिर्यस्य तौ वन्दे रघुनन्दनं। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं। कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजौ वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखा वन्दे वाल्मीकिकोकिलम्। आपदाह भर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। भर्जनं भवबीजानां भर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं। रामो राजमणि सदा विजयते रामं रमेशं भजे। रामेणाभ्यता निशाचरचमू रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामः सदा सोऽस्म्यहं। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे। सहस्रनाम तत्तुल्यं राम नाम वरानने। इति श्रीबुधकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णं। श्रीसीतारामचन्द्रार्पणमस्तु। शुभं भवतु, शुभं भवतु, शुभं भवतु।